अग्नि च मे सोम च मे प्रजापति च मे इंद्रश्च मे बृहस्पतिश्च मे मित्रश्च मे वरुणश्च मे त्वष्टा च मे धाता च मे विष्णुश्च मे सर्वे देवाश्च मे पृथिवी च मे अंतरिक्षं च मे द्यौश्च मे गजश्च मे दिशश्च मे मूर्तयश्च मे अर्धयश्च मे ऋतवश्च मे संवत्सरश्च मे मेधाश्च मे अक्षश्च मे द्रविणं च मे यशश्च मे श्रेयश्च मे वायश्च मे बृहद्वयश्च मे सहस्रं च मे अयुतं च मे च मे च मे हविष्यश्च मे घृतं च मे अजि च मे वायु च मे प्रणवाश्च मे नवश्च मे सत्नं च मे ऐक्षितं च मे वासश्च मे अलङ्कृतिश्च मे गृह्याश्च मे पशवश्च मे पुरुषश्च मे रसायनं च मे गव्यूतिश्च मे अश्व्यूतिश्च मे विशालं च मे तिष्ठतं च मे तन्मे मनः शान्ति च मे च मे च मे अन्नं च मे अन्नाद्य च मे वसुनी च मे पशवश्च मे प्रजश्च मे पश्य च मे तनुश्च मे वयश्च मे प्राणश्च मे पानश्च मे ज्ञानश्च मे चक्षुश्च मे श्रोत्रं च मे मनश्च मे वाक् च मे आत्मा च मे च मे च मे श्रियं च मे यशो च मे भयं च मे भद्रं च मे रैश्च मे पुमांसं च मे जनयं च मे सूत्रां च मे रोहिणीं च मे सीरं च मे यवाश्च मे गवाश्च मे अश्वाश्च मे रथाश्च मे गवाश्च मे मधु च मे सुतं च मे च मे च मे समं च मे विषमं च मे सुसं च मे क्षीरं च मे वदत् च मे व्रात्यानां पतिश्च मे वसुनां पतिश्च मे रुद्राणां पतिश्च मे आदित्यानां पतिश्च मे सविता च मे पूषा च मे असूर्यं च मे च मे च मे प्रतिष्ठा च मे विश्वं च मे वृष्टि च मे हविर्धानं च मे अरुत्तं च मे शरणं च मे मयस्करं च मे भेषजं च मे भेषजपतिश्च मे रसं च मे रसपतिश्च मे च मे च मे स्वाहा च मे वशश्च मे वाष्य च मे आहुतिश्च मे प्रशाश्च मे पक्षाश्च मे पर्शाश्च मे प्रस्थिताश्च मे चात्वालाश्च मे द्रोणाश्च मे पुत्राश्च मे निष्ठाश्च मे अग्निद्रश्च मे च मे च मे विनियोगश्च मे यज्ञश्च मे क्रतुश्च मे होतारश्च मे अद्धर्युश्च मे उरुगायश्च मे गाथाश्च मे संहिता च मे यजुषि च मे सामानि च मे प्रवर्ग्याश्च मे उपांशश्च मे ग्रहाश्च मे च मे च मे एक च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयस्त्रिंशत् च मे त्रिंशत् च मे सहस्रं च मे अयुतं च मे नियतं च मे अनियतं च मे तैर्यज्ञं च मे च मे च मे अग्नः च मे यश्च मे सोमश्च मे गरुडश्च मे आदित्या च मे विश्वेदेवाश्च मे वामः च मे प्रजापतिश्च मे धाता च मे विष्णुश्च मे च मे च मे सौहार्चसं च मे सुवीर्यं च मे बिलं च मे होचश्च मे सहश्च मे अयद्ष्मं च मे नान्बुर्यं च मे जीवात्तं च मे दीर्घायुक्तं च मे व्रतं च मे हथयं च मे शान्तिश्च मे मायुतं च मे कुवीरं च मे
चमे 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 अग्नि चमे सोम चमे प्रजापति चमे इंद्रश्च मे बृहस्पतिश्च मे मित्रश्च मे वरुणश्च मे त्वष्टा च मे धाता च मे विष्णुश्च मे सर्वे देवाश्च मे पृथिवी च मे अंतरिक्षं च मे द्यौश्च मे रजश्च मे दिशश्च मे मूर्तयश्च मे अर्धयश्च मे ऋतवश्च मे संवत्सरश्च मे मेधाश्च मे अक्षश्च मे द्रविणं च मे यशश्च मे श्रेयश्च मे वायश्च मे बृहद्वयश्च मे सहस्रं च मे अयुतं च मे चमे चमे हविष्यश्च मे घृतं च मे रजि च मे वायु च मे प्रणवाश्च मे दवश्च मे सत्नं च मे ऐक्षितं च मे वासश्च मे अलङ्कृतिश्च मे गृह्याश्च मे पशवश्च मे पुरुषश्च मे रसायनं च मे गव्यूतिश्च मे अश्व्यूतिश्च मे विशालं च मे तिष्ठतं च मे तन्मे मनः शान्ति च मे चमे चमे अन्नं च मे अन्नाद्य च मे वसुनी च मे पशवश्च मे प्रजश्च मे पश्च च मे तनुश्च मे वयश्च मे प्राणश्च मे पानश्च मे ज्ञानश्च मे चक्षुश्च मे श्रोत्रं च मे मनश्च मे वाक् च मे आत्मा च मे चमे चमे श्रियं च मे यशो च मे भयं च मे भद्रं च मे रेश्च मे पुमांसं च मे जनयं च मे सूत्रां च मे रोहिणीं च मे सीरं च मे यवाश्च मे गवाश्च मे अश्वाश्च मे रथाश्च मे गवाश्च मे मधु च मे सुतं च मे चमे चमे समं च मे विषमं च मे सुषमं च मे क्षीरं च मे वदत् च मे व्रत्यानां पतिश्च मे वसुनां पतिश्च मे रुद्राणां पतिश्च मे आदित्यानां पतिश्च मे सविता च मे पूषा च मे असूर्यं च मे चमे चमे प्रतिष्ठा च मे विश्वं च मे वृष्टि च मे हविर्धानं च मे अरुत्तं च मे शरणं च मे मयस्करं च मे भेषजं च मे भेषजपतिश्च मे रसं च मे रसपतिश्च मे चमे चमे स्वाहा च मे वशत् च मे भाष्य च मे आहुतिश्च मे प्रशाश्च मे पक्षाश्च मे पर्क्षाश्च मे प्रस्थिताश्च मे चात्वालाश्च मे द्रोणाश्च मे गोत्राश्च मे निष्ठाश्च मे अग्निद्रश्च मे चमे चमे विनियोगश्च मे यज्ञश्च मे क्रतुश्च मे होतारश्च मे अद्धर्युश्च मे उरुगायश्च मे गाथाश्च मे संहिता च मे यजुषि च मे सामानि च मे प्रवर्ग्याश्च मे उपांशश्च मे ग्रहाश्च मे चमे चमे एक च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयस्त्रिंशत् च मे त्रिंशत् च मे सहस्रं च मे अयुतं च मे नियतं च मे अनियतं च मे तैर्यज्ञं च मे चमे चमे अग्नः च मे यश्च मे सोमश्च मे मरुतश्च मे आदित्या च मे विश्वेदेताश्च मे वामः च मे प्रजापतिश्च मे धाता च मे विष्णुश्च मे चमे चमे सौहार्चसं च मे सुवीर्यं च मे बिलं च मे होचश्च मे सहश्च मे अयद्ष्मं च मे नान्बुर्यं च मे जीवात्तं च मे दीर्घायुक्तं च मे अमृतं च मे
पाठयं च मे शान्तिश्च मे मायुधं च मे कुवीरं च मे चमे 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 अग्नि च मे सोम च मे प्रजापति च मे इन्द्रश्च मे बृहस्पतिश्च मे मित्रश्च मे वरुणश्च मे त्वष्टा च मे धाता च मे विष्णुश्च मे सर्वे देवाश्च मे पृथिवी च मे अन्तरिक्षं च मे द्यौश्च मे गजश्च मे दिशश्च मे मूर्तयश्च मे अर्धयश्च मे ऋतवश्च मे संवत्सरश्च मे मेधाश्च मे अक्षश्च मे द्रविणं च मे यशश्च मे श्रेयश्च मे वायश्च मे बृहद्वयश्च मे सहस्रं च मे अयुतं च मे चमे चमे हविष्यश्च मे घृतं च मे अजि च मे वायु च मे प्रणवाश्च मे तवश्च मे सत्नं च मे ऐक्षितं च मे वासश्च मे अलङ्कृतिश्च मे गृह्याश्च मे पशवश्च मे पुरुषश्च मे रसायनं च मे गव्यूतिश्च मे अश्व्यूतिश्च मे विशालं च मे तिष्ठतं च मे तन्मे मनः शान्ति च मे चमे चमे अन्नं च मे अन्नाद्य च मे वसुनी च मे पशवश्च मे प्रजश्च मे पश्य च मे तनुश्च मे वयश्च मे प्राणश्च मे पानश्च मे ज्ञानश्च मे चक्षुश्च मे श्रोत्र च मे मनश्च मे वाक् च मे आत्मा च मे चमे चमे श्रियं च मे यशो च मे भयं च मे भद्रं च मे रैश्च मे पुमांसं च मे जनयं च मे सूत्रां च मे रोहिणीं च मे सीरं च मे यवाश्च मे गवाश्च मे अश्वाश्च मे रथाश्च मे गवाश्च मे मधु च मे सुतं च मे चमे चमे समं च मे विषमं च मे सुसं च मे क्षीरं च मे वदत् च मे व्रात्यानां पतिश्च मे वसुनां पतिश्च मे रुद्राणां पतिश्च मे आदित्यानां पतिश्च मे सविता च मे पूषा च मे असूर्यं च मे चमे चमे प्रतिष्ठा च मे विश्वं च मे वृष्टि च मे हविर्धानं च मे अरुत्तं च मे शरणं च मे मयस्करं च मे भेषजं च मे भेषजपतिश्च मे रसं च मे रसपतिश्च मे चमे चमे स्वाहा च मे वशं च मे वाष्य च मे आहुतिश्च मे प्रशाश्च मे पक्षाश्च मे पर्शाश्च मे प्रस्थिताश्च मे चात्वालाश्च मे द्रोणाश्च मे पुत्राश्च मे निष्ठाश्च मे अग्निद्रश्च मे चमे चमे विनियोगश्च मे यज्ञश्च मे क्रतुश्च मे होतारश्च मे अद्धर्युश्च मे उरुगायश्च मे गाथाश्च मे संहिता च मे यजुषि च मे सामानि च मे प्रवर्ग्याश्च मे उपांशश्च मे ग्रहाश्च मे चमे चमे एक च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयस्त्रिंशत् च मे त्रिंशत् च मे सहस्रं च मे अयुतं च मे नियतं च मे अनियतं च मे तैर्यज्ञं च मे चमे चमे अग्नः च मे यश्च मे सोमश्च मे गरुडश्च मे आदित्या च मे विश्वेदेवाश्च मे वामः च मे प्रजापतिश्च मे धाता च मे विष्णुश्च मे चमे चमे सोहर च
सुरसं च मे सुवीर्यं च मे बिलं च मे होचश्च मे सहश्च मे अयदुष्मं च मे नान्बर्यं च मे जीवात्तं च मे दीर्घायुत्क्तं च मे व्रतं च मे हठयं च मे शान्तिश्च मे मायुतं च मे तुविरं च मे च मे च मे च मे च मे